पीयूषं द्युतिबिम्ब माननमिषाज जच्छ्नास्मितच्छद्मना शैलेन्द्रं कुचकैतवाद्बलिकुल व्याजाद् वहन्त्यैर्नदी रर्धङ्गाय शिवस्य विश्वनिधये मूलप्रकृत्यै नमः। प्रालेया चलकन्यकाकुचतटी पत्रावली शिल्पिनः पृङ्खद्भाल विलोचनारलसिखा निस्फीतचेतो भुवः दैवश्येन्दु विभूषणस्य सुचिरं पादारविन्दद्वयम् जस्मान् पातु सुरासुरेश्वर शिरो रत्नांशु किञ्जल्कितं रत्नांशु किञ्जल्कितं जेनाक्षरसमाम्नाय मधिगम्य महेश्वरात् कृष्णं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। हरिः ओम्। सर्वेभ्यः सर्वाभ्यः अहं स्वागतं व्याहरामि। भुवनेश्वर संस्कृत परिषद अध्यक्षपादाः सम्माननीयाः राजेन्द्र प्रसाद कृषि विश्वविद्यालयस्य कुलाधिपतयः प्रोफेसर प्रफुल्ल कुमार मिश्र महाभागाः, अस्माकं परिषदः उपाध्यक्षाः स्नातक उत्कल विश्वविद्यालयस्य स्नातकोत्तर संस्कृत विभागस्य उपाध्यक्षाः डॉक्टर ब्रजसुन्दर मिश्र महाभागाः, अस्माकं परिषदः संपादकाः डॉक्टर मार्कंड दास महाभागाः, अन्यतम सचिवाः डॉक्टर जगमोहन आचार्य महाभागाः, डॉक्टर हरेकृष्ण मिश्र महाभागाः, सर्वेषां कृते अहं स्वागतं व्याहरामि। अपि च अद्यतन चर्चासत्रस्य ये खलु मूर्धन्यभूताः पंडिताः वैयाकरणाः सन्ति, श्री जगन्नाथ संस्कृत विश्वविद्यालयस्य प्राध्यापकाः आसन्, लब्धावसराः प्रोफेसर किशोरचंद्र पाढ़ी महाभागान् तान् अपि अहं स्वागतं भूयः स्वागतं व्याहरामि। अद्यतन चर्चासत्रस्य विषयः वयं सर्वे पूर्वकालांशे पूर्वचर्चासत्रे तु तत्र आलोचितमस्ति। इदानीम् अग्रे अपि आलोचना भविष्यति परिभाषा प्रकरण विषये। तर्हि अहम् अन्ये ये सदस्याः सन्ति तान् अपि अहं स्वागतं व्याहरामि। ये खलु अध्यापकाः, ये खलु छात्राः छात्राश्च सर्वे सन्ति, अन्तर्जालीय पुट मध्ये ये संयोजिताः सन्ति तेषां सर्वेषां कृते अहं स्वागतं व्याहरामि। इदानीं प्रोफेसर किशोरचंद्र पाढ़ी महाभागान् अनुरुन्धे अद्यतन चर्चासत्रस्य प्रारम्भं कुर्वन्तु इति प्रोफेसर किशोरचंद्र पाढ़ी महाभागाः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। मूकं करोति वाचालं अंगं लंघयते गिरिं
यत्कृपातमहं वन्दे परमानन्दमाधवम्। परम सम्माननीयाः भुवनेश्वर संस्कृत परिषदः अध्यक्षाः, राजेन्द्र कृषि विश्वविद्यालयस्य कुलाधिपतयः, सुष्ठु प्रशासकाः, आशु कवयः, प्रोफेसर प्रफुल्ल कुमार मिश्र महोदयाः, अस्याः परिषदः उपसभापतयः प्रोफेसर ब्रजकिशोर मिश्र महोदयाः, अस्याः परिषदः संपादकाः डॉक्टर मार्कंडदास महोदयाः, डॉक्टर जगमोहन मिश्र महोदयाः, संयोजकाः डॉक्टर सुजीत मिश्र महोदयाः, अपरे अपि मिश्र महोदयाः नाम तु विस्मृतम्, समुपस्थिताः विद्वत्तल्लजाः आचार्याः, प्राध्यापकाः, प्राध्यापिकाः, समुपस्थिताः छात्राः छात्राश्च, सिद्धांत कौमुदी ग्रंथस्य परिभाषा प्रकरणं समाश्रित्य अत्र चर्चा प्रचलति। अस्मिन् क्रमे अद्य अलोन्तस्य इति सूत्रम् आधृत्य चर्चा करिष्यते। इतः पूर्वम् अस्माभिः आलोचितं पूर्वे दिवसे तस्मिन् नीति निर्दिष्ट पूर्वस्य तस्मादित्युत्तरस्य इति परिभाषा द्वयस्य चर्चा अस्माभिः कृता। अद्य तु अलोन्तस्य इति सूत्र विषये विचारः करिष्यते। अलोन्तस्य इति सूत्रम् अष्टाध्यायी ग्रन्थस्य प्रथम अध्यायस्य प्रथम पादस्य 250तमं सूत्रम्। षड्विधेषु सूत्रेषु इदं परिभाषा सूत्रं वर्तते। यथा संज्ञा सूत्रं स्वयं किमपि न करोति, तथैव परिभाषा सूत्रं स्वयं कस्यापि कार्यस्य विधानं न करोति, किन्तु विधिशास्त्रेण नियमशास्त्रेण च साकम् एकवाक्यतां विदधाति। अतएव परिभाषा सूत्रं विधिशेषभूतम् इति प्रवादः वर्तते। इदं परिभाषा सूत्रम् अन्यैः सूत्रैः साकं मिलित्वा एकवाक्यतया सूत्रार्थं निरूपयति। एवं च सूत्रस्य अर्थनिर्णये, सूत्रस्य अर्थप्रतिपादने परिभाषा सूत्रं नियमयति, उपकरोति च। अलोन्तस्य इति सूत्रेण आगम विषयकाः नियमाः न विहिताः। अलोन्तस्य इति सूत्रेण आदेश विषयकाः नियमाः विहिताः वर्तते। यथा अष्टाध्यायी ग्रन्थे अतो दीर्घोजयि इति सूत्रं वर्तते। पठधातोः लट् लकारे उत्तम पुरुषे एकवचने पठ धातोः मित् प्रत्ययः भवति। अस्मिन् समये अस्याम् अवस्थायाम् अंगसंज्ञकस्य पठ धातोः अतो दीर्घोजयि इति सूत्रेण दीर्घ प्राप्नोति। तर्हि तत् पठो धातु वर्तते, तस्य अतो दीर्घजयि इति सूत्रेण दीर्घ प्राप्नोति। परन्तु कस्य दीर्घः इति शंका भवति। अत्र
अलोन्तस्य इति परिभाषया अन्त्यस्य पदघटकस्य अकारस्य न सम्पूर्णस्य पठधातु इत्यस्य दीर्घ तत्र पठधातु इत्यत्र यः अन्त्ये वर्तते अकारः तस्य अकारस्य दीर्घो भवति। यतोहि अतः इति षष्ट्यन्तं पदं वर्तते अतो दीर्घो जञ् इत्यत्र अतः इति षष्ट्यन्तं पदं वर्तते अतएव षष्ट्यन्तं पदं दृष्ट्वा अलोन्तस्य इति परिभाषु सूत्रं गत्वा तत्र नियमयति अन्त्यस्य अकारस्य दीर्घो भवति। अतएव पठ इत्यत्र ठ घटकस्य अकारस्य दीर्घे आकारे पठामि इति रूपं भवति। अग्रे तु विचारः करिष्यते, केवल उपक्रम निमित्तम् एतद् उदाहरणं मया प्रस्तुतम्। अधुना सूत्रस्य अर्थविषये विचारः करिष्यते। इदं द्विपदात्मकं सूत्रं वर्तते। अस्मिन् सूत्रे पदद्वयम् अस्ति। अलः इति एकं पदम्, अन्त्यम् इति अपरं पदम्। अलः इति षष्ट्यन्तं पदं वर्तते। तत्र अल् शब्दस्य कः अर्थः न अल् शब्दः अत्र प्रत्याहारबोधकः। अयूण् इत्यत्र आदौ अकारः वर्तते, हल् इत्यत्र अन्ते लकारः वर्तते। अकार आदाय लकार पर्यन्तं ये वर्णाः सन्ति ते अल् प्रत्याहार शब्दवाच्याः भवन्ति। अतएव अल् शब्दः अत्र प्रत्याहारबोधकः। अयूण् सूत्रस्थ अकारम् आरभ्य हल् सूत्रस्थस्य लकारान्त वर्ण वाचकस्य तत्र प्रत्याहारः भवति। अतएव अल् इति उक्ते सर्वे वर्णाः अत्र पूर्यन्ते। अल् कथनेन सर्वे वर्णाः अत्र भवन्ति। किन्तु लक्ष्ये सर्वेषां वर्णानाम् उपस्थितिः नैव भवति। अतएव अल् शब्दः लक्ष्ये एकस्य वर्णस्य बोधकः। अल् नाम एकः वर्णः। अतः अस्मिन् सूत्रे गृहीतः, पठितः, उच्चारितः यः अल् शब्दः सः अल् शब्दः वर्णस्य वाचकः। नाम अ इति अल्, क इति अल्, ह इति अल्, वर्णस्य पर्यायः अत्र अल् शब्दः। अल् इति यदुक्तम् अलः, अलः इति षष्ट्यन्तं पदं, षष्टि एकवचने गसन्तं पदं। तत्र अल् शब्दात् गस् विभक्ति वर्तते। एवं च अन्त्यस्य इत्यपि षष्ट्यन्तं पदम्। अतएव अलः इति विशेष्यवाचकं पदम्, अन्त्यस्य इति तस्य विशेषणं भवति। एवं च अन्त्यस्य इत्यत्र या षष्ठी सा तु अनिर्धारित संबंधार्थिका षष्ठी भवति। अतएव अलोन्तस्य इति सूत्रं प्रति षष्ठी स्थाने इति अनुवर्तते। षष्ठी पदं तृतीयया विपरिणम्यते। विधीयमानः आदेशः इति अध्याह्रियते। एवं च सूत्रस्य अर्थः भवति स्थानषष्ट्या विधीयमानः आदेशः अन्त्यस्य अलः स्थाने भवति इति सूत्रार्थः उपपद्यते। स्थानषष्ट्या विधीयमानः आदेशः अन्त्यस्य अलः स्थाने भवति। यत्र स्थाने षष्ठी वर्तते, स्थान षष्ठी द्वारा यत्र आदेशः भवति सः आदेशः कस्य स्थाने न अन्त्यस्य अलः स्थाने भवति इति सूत्रार्थः। तत्र षष्ठी इति पदं, स्थाने इति पदं
उभयं पदं षष्ठी स्थाने योगा इति सूत्रात् नानुवर्तते इति केचन कथयन्ति। केचन टीकाकाराः कथयन्ति स्थाने योगा इति एकं पदं वर्तते, तस्य एकस्य पदस्य एकांशः नानुवर्तते, अतएव षष्ठी स्थाने योगा इति सूत्रात् षष्ठी पदं स्थाने अंतरतम इति सूत्रात् स्थाने पदम् अनुवर्तते। अतएव सूत्रद्वयात् यथाक्रमम् अत्र पदद्वयस्य अनुवर्तनं भवति इति वैद्यनाथ पायकुण्ड महोदयेन उक्तम्। तत्र सूत्रस्य अर्थः भवति षष्ठी निर्दिष्टस्य अन्त्यस्य अलः आदेशः स्यात् इति सिद्धान्त कौमुद्यां वृतौ दीक्षितेन उक्तमस्ति। अलोन्तस्य इति सूत्रस्य अर्थः सिद्धान्त कौमुद्यां भट्टोजी दीक्षितेन उक्तं यत् षष्ठी निर्दिष्टस्य अन्त्यस्य अलः आदेशः स्यात् इति। अधुना तत्र अस्य सूत्रस्य किम् उदाहरणं भवति एतद् विषये चर्चा क्रियते। त्यदादीनाम् आह इति एकं सूत्रं वर्तते। तस्य सूत्रस्य अर्थः भवति यदादि गणपठितानां शब्दानाम् अकारादेशो भवति। यदादि गणपठितानां शब्दानाम् अकारादेशो भवति। यथा तत्शब्दस्य प्रथमा विभक्तौ एकवचने सः इति रूपं भवति। अत्र यदादीनाम् इति षष्ट्यन्तं पदं वर्तते। षष्ठी विभक्तौ बहुवचने अस्ति यदादीनाम् इति षष्ट्यन्तं पदं वर्तते। एवं च यदादि शब्दस्य अन्त्यवर्णस्य स्थाने अकारादेशो भवति। यदादि गणपठितानां शब्दानाम् अकारादेशो भवति तर्हि तद् इत्यत्र कस्य स्थाने अकारादेशः इति जिज्ञासायां तत्र अलोन्तस्य इति सूत्रं गत्वा नियमयति यत् अन्त्यस्य अवर्णस्य स्थाने अकारादेशः। अन्त्यः वर्णः भवति दकारः, अतएव यदि इत्यत्र दकारस्य स्थाने अकारादेशो भवति। एवं च तत्र दिव औत् इति एकं सूत्रं वर्तते। दिव् शब्दस्य औकारादेशो भवति इति अस्य सूत्रस्य अर्थः। दिवः इति षष्ट्यन्तं पदं वर्तते, अतएव षष्ट्यन्तं पदं दृष्ट्वा अलोन्तस्य इति सूत्रं तत्र गत्वा किं कथयति दीप् शब्दस्य औकारादेशः। तर्हि कस्य औकारादेशः, कस्मिन् स्थाने औकारादेशः इति सन्देहे अलोन्तस्य इति सूत्रं नियमयति यत् अन्त्यस्य अलः स्थाने औकारादेशः। अन्त्यः अल् भवति अत्र वकारः, दीप् इत्यत्र अन्त्यवर्णः भवति वकारः, अतएव वकारस्य स्थाने औकारादेशः भवति। एवं च द्यौः इति रूपं सिद्ध्यति। इतः पूर्वं मयापि उक्तम् अतो दीर्घजयि अतः इति षष्ट्यन्तं पदं वर्तते। अतएव पठमि इति अवस्थायां वा पठमस् इति अवस्थायां पठमस् इति अवस्थायां तत्र पठ इत्यत्र ठकार घटकस्य अकारस्य दीर्घो भवति, अन्त्यस्य वर्णस्य दीर्घः। पठ इत्यत्र अन्त्यवर्णः अकारः, अतएव तस्य दीर्घादेशे पठामि पठाव पठामि। अत्र अस्माभिः विचार्यते स्थानपदस्य अनुवर्तनं कथं भवति। मया उक्तम् इतः पूर्वं षष्ठी स्थाने योगा इति सूत्रात् षष्ठी पदम् अनुवर्तते, एवं च स्थाने अन्तरतम इति सूत्रात् स्थाने पदम् अनुवर्तते।
अतएव स्थान पदस्य यत् अनुवर्तनं भवति इति उच्यते, तत्र अनुवर्तनस्य किं फलम् अस्ति, किं प्रयोजनम् अस्ति, किमर्थं स्थानपदम् अत्र अनुवर्तते विचारे। तर्हि अलोन्तस्य इति सूत्रेण किं भवति न तस्य अवयवषष्ठित्व कल्पना स्थाने पदानुवर्तनस्य किं प्रयोजनम् इति जिज्ञासा भवति। यत्र अलोन्तस्य भवति तत्र अवयवषष्ठी भवति, अलः अन्त्यस्य अलः, अतएव अवयवषष्ठी यदा अस्माभिः कल्प्यते तदा स्थाने पद अनुवर्तनस्य किमपि प्रयोजनं नास्ति इति प्रश्नः समुदेति। किन्तु अत्र स्थाने ग्रहणस्य प्रयोजनं भवति। इट् यदा भवति इडागमः तत्र तृच् ऋकारात् पूर्व मा भूत् इत्यर्थः। लिखितेन उक्तं स्थाने इत्यादि किमर्थं न इट् तृच् ऋकारात् पूर्व मा भूत् इति। अर्थात् अस्य कथनस्य अयमेव आशयः भवति। षष्ठी विभक्ति द्वारा यदा निर्देशः भवति षष्ठी विभक्त्या निर्देशेन विधीयमानस्य आदेशमात्रस्य यदि ग्रहणं स्यात् तर्हि यदा भूधातुः तृच् प्रत्ययः विधीयते तर्हि अर्धधातुकस्य इड्वलादेः इत्यनेन विधीयमानः इडागमः अनया परिभाषया अन्त्यस्य अलः ऋकारस्य अवयवः अर्थात् ऋकारात् पूर्वं स्यात्। तद्वारणाय स्थाने पदम् अनुवर्तते। स्थाने पदस्य यदि अनुवर्तनं स्यात् तर्हि इडागमस्य स्थाने विधीयमानत्व अभावात् इति विधौ अलोन्तस्य परिभाषा न प्रवर्तते। इति इत्यत्र तकारः इत्संज्ञकः भवति। अनेन अवयवषष्ठे अनुमीयते। अतएव अर्धधातुकस्य इति न स्थाने षष्ठी। यत्र स्थाने षष्ठी तत्रैव अलोन्तस्य इति सूत्रं प्रवर्तते। किन्तु अत्र अर्धधातुकस्य इति बलादेः इत्यत्र न स्थाने षष्ठी अवयवषष्ठी भवति। अतएव अलोन्तस्य परिभाषा तत्र न प्रवर्तते। पुनरपि प्रश्नः भवति अन्त्यग्रहणस्य किं फलम्? अलोन्तस्य इति सूत्रे अन्त्यग्रहणस्य किं फलं भवति इति प्रश्नः आगच्छति। अत्र अलः इति षष्ठी एकवचने रूपं भवति। एवं च अल् शब्दस्य प्रथमा विभक्तौ बहुवचने अपि अलः इति रूपं भवति। अतः अत्र अलः इति कथनेन अस्माकं मनसि सन्देहः आगच्छति। अलः इति षष्ट्यन्तं पदम् अथवा प्रथमान्तं पदम्, अर्थात् ङसन्तं पदम् अथवा जसन्तं पदम्। अल् इत्यत्र ङस् विभक्तिः अथवा यस् विभक्तिः इति सन्देहः भवति। किन्तु तत्र न प्रथमान्तं पदं षष्ट्यन्तं पदं वर्तते। कथं ज्ञायते? न सूत्रे अन्त्यस्य इति षष्ट्यन्तं पदं वर्तते। तस्य षष्ट्यन्तपदस्य साहचर्यात् सहोच्चारितत्वात् अलः इति षष्ट्यन्तं पदम्, न तु प्रथमा बहुवचनान्तम्। अन्त्यस्य इति षष्ट्यन्तं पदम्, अलः इति षष्ट्यन्तं पदम्। अतः अलः इत्यस्य अन्त्यस्य इति विशेषणं भवति। अतएव अन्त्यस्य अलः स्थाने आदेशः भवति इति अर्थः सम्पद्यते।
एवं च यदि अस्माभिः कथ्यते अलः इति प्रथमा विभक्तौ बहुवचने वर्तते, प्रथमान्तं पदं स्यात्, तर्हि स्थाने षष्ट्या विधीयमानः अलरूप आदेशः अन्त्यस्य स्थाने भवति इति अर्थः स्यात्। अत्र बहुत्वम् अविवक्षितं भवति। तथा च अनेकाल्सित् सर्वस्य इति सूत्रे अलग्रहणं न कर्तव्यं स्यात्। अतएव प्रथमान्तं न भवति, षष्ट्यन्तं एव। अत्र सूत्रे अलः इति कथनस्य किं प्रयोजनम् इति विचारे, यदि अलः इति पदं न दत्तं स्यात् तर्हि परमविद्वस् शब्दस्य तृतीया विभक्ति द्विवचने अथवा चतुर्थी विभक्तौ द्विवचने परम विद्वस् प्लस भ्याम अत्र एकं सूत्रं वर्तते, वसु स्रंसु ध्वंसु अनडुहां द। अनेन सूत्रेण दकारादेशो अत्र पदस्य इति अधिकारोऽपि वर्तते। अतएव किं भवति, विद्वस् परम विद्वस् इत्यत्र विद्वस् इति सम्पूर्णस्य पदस्य स्थाने दकारादेशः प्राप्नोति। एतादृशः आदेशः अस्माकं न इष्टः। समुदायस्य विद्वत् इति पदस्य स्थाने दकारादेशः अस्माकं न इष्टः। अत्र सूत्रे अल्पदग्रहणात् किं भवति, अन्त्यस्य अलवर्णस्य दकारादेशः। अत्र अन्त्यः अलवर्णः भवति सकारः। विद्वस् इत्यत्र अन्त्यः अलवर्णः भवति सकारः। अतएव सकारस्य दकारादेशः भवति। यदि सकारस्य दकारादेशः स्यात् तर्हि परम विद्वत्भ्याम् इति प्रयोगः निष्पद्यते। अतएव अल् शब्दः एकवर्णस्य पर्यायः इति आदौ मया उक्तम्। तत्र विद्वत् शब्दे अनेके अलः सन्ति, अनेके वर्णाः सन्ति। अतः अलोन्तस्य इति सूत्रेण नियमः भवति, अन्त्य अलमात्रस्य सकारस्य स्थाने दकारादेशो भवति इति नियमः कृतः। एवं च यदि अलोन्तस्य इति सूत्रं नियमः क्रियते तर्हि नियम प्रकारः कीदृशः स्यात् इति यदि विचारः अस्माभिः करिष्यते तर्हि अलोन्तस्य इति सूत्रं नियमद्वयं करोति। प्रथमः नियमः भवति अलः एव आदेशः, द्वितीयः नियमः भवति अन्त्यस्य एव आदेशः। अर्थात् एकस्य अलवर्णस्य स्थाने आदेशो भवति, एवं च अन्त्यस्य एव आदेशः भवति। अनेन प्रकारेण अत्र नियमद्वयं विहितम्। तदनन्तरं विचारः करिष्यते। मया इतः पूर्वं बहुवारम् उक्तं लिङ्गवती परिभाषायाः लक्षणं भवति। तर्हि अलोन्तस्य इति परिभाषासूत्रस्य किं लिङ्गम् इति यदि विचारः भवति तर्हि अल् समुदाय बोधक पदोत्तरं स्थानषष्ठी अस्याः परिभाषायाः लिङ्गं भवति। अर्थात् स्थाने विधीयमानः इति प्रत्याशत्या लभ्यते। एवं च अल् समुदायक बोधोत्तरं यत्र स्थानषष्ठी तत्र अन्त्यस्य अलः इत्यस्य उपस्थितिः भवति। अतएव
त्यदादिनामः इत्यत्र त्यदिति अल् समुदायोत्तरं स्थानषष्ठी निर्देशात् अन्त्यस्य अलः उपस्थितिः जायते। एवंच इतः इत सर्वनाम स्थाने अत्र सूत्रे तु अलन्तस्य सूत्रस्य प्रवृत्ति नैव भवति। अत्र इतः इति षष्ट्यन्तं पदं वर्तते, तथापि अत्र अलन्तस्य परिभाषायाः प्रवृत्तिः नैव भवति। कथं न प्रवर्तते? इतः इति यत् षष्ट्यन्तं पदं वर्तते तत् षष्ट्यन्त पदेन ईकार रूप स्थानिनः निर्देशः भवति। अतएव स्थानी निर्देशात् अलन्तस्य परिभाषा न प्रवर्तते। अल् समुदायस्य उत्तरोत्तरत्वं नास्ति। अतएव अत्र स्थानषष्ठी अभावात् यं परिभाषा नोपतिष्ठते। परिभाषायाः प्रवृत्तिस्थलं यदि विविच्यते तर्हि इयं परिभाषा केवलम् आदेश विषये प्रवर्तते, किन्तु आगम विषये न प्रवर्तते। अत्र सूत्रे केचन कथयन्ति कथम आदेश विषयीयं परिभाषा प्रवर्तते। अत्र विषये केचन कथयन्ति इग् ह्रस्वादेशे इति सूत्रात् आदेशे इति पदस्य अनुवर्तनं भवति। एवं च सप्तम्यन्तं पदम् आदेशे इति प्रथमान्तेन विपरिणम्यते। अतएव स्थाने विधीयमानः आदेशः इति अर्थः लभ्यते। एवं च केचन आदेश इत्यस्य अध्याहारं स्वीकुर्वन्ति, केचन तत्र अस्तु न आगम विधायक शास्त्रे अस्याः परिभाषायाः प्रवृत्तिः न भवति। एवं च इदं सूत्रं षष्ठी स्थाने योगा इति सूत्रस्य अपवाद सूत्रं भवति। अलन्तस्य इति सूत्रस्य विचारः समाप्तः। अधुना संक्षेपेण अपि कथयामि, यतोहि छात्राः अत्र वर्तन्ते। अलन्तस्य इति परिभाषा सूत्रं वर्तते। अलन्तस्य इति सूत्रम् आदेश विषये एव नियमयति। अनेन सूत्रेण आदेश विषयतः नियमः विहितः। अल् शब्दः अत्र वर्णवाचकः। अलः इति षष्ट्यन्तं पदं वर्तते। अन्त्यम् इति अनिर्धारित संबंधार्थिका षष्ठी भवति। अन्त्यस्य इति अलः विशेषणम्। स्थाने षष्ट्या विधीयमानः आदेशः अन्त्यस्य अलः स्थाने भवति इति सूत्रार्थः। एवं च अन्त्यस्य इति पदसाहचर्यात् अलः इति षष्ट्यन्तं वा गसन्तं पदं वर्तते, न तु प्रथमान्तं दशन्तं पदम्। एवं च सूत्रे द्विविधः नियमः भवति। एकः नियमः अलः एव, द्वितीयः नियमः अन्त्यस्य एव। एवं च स्थाने षष्ठी अस्याः परिभाषायाः लिङ्गं भवति। आदेश विषये इयं परिभाषा नोपतिष्ठते। एवं च षष्ठी स्थाने योगा इत्यस्य सूत्रस्य अपवादभूतं सूत्रं भवति अलन्तस्य। अस्तु नाम तदनन्तरम् अपरं सूत्रं वर्तते ङिच् च।
ङिच्च इति सूत्र विषये अधुना विचारः करिष्यते। एतदपि परिभाषा सूत्रम् यथा अलोन्तस्य इत्यत्र आदेश विषये नियमः भवति, तथैव आदेश विषये नियमः क्रियते ङिच्च इति सूत्रेण। एक वर्णात्मक आदेश विषये पाणिनिना सूत्रद्वयं प्रणीतम्। प्रथमं सूत्रं भवति अलोन्तस्य, द्वितीयं सूत्रं भवति ङिच्च। अनेक वर्णात्मक आदेश विषये अनेकाल्सित् सर्वस्य इति सूत्रम् अपि पाणिनिना विरचितम्। एवं च विप्रतिषेधे परं कार्यम् इति सूत्रेण पूर्वसूत्रपेक्षया परसूत्रस्य बलवत्वं प्रतिपाद्यते। अतः अलोन्तस्य सूत्रापेक्षया ङिच्च इति परसूत्रं वर्तते, अतएव परत्वात् बलवत्वम् अस्ति। एवं च अलोन्तस्य ङिच्च इति सूत्रद्वयापेक्षया अनेकाल्सित् सर्वस्य इति सूत्रं परं भवति, अतएव अनेकाल्सित् सर्वस्य इति सूत्रं बलवत् भवति। परन्तु ङिच्च इति सूत्रापेक्षया अनेकाल्सित् सर्वस्य इति सूत्रस्य परत्वात् यद्यपि बलवत्वम् अस्ति, तथापि ङिच्च इति सूत्रम् अपवादसूत्रं भवति। कस्य अपवादः? अनेकाल्सित् सर्वस्य इत्यस्य अपवादः भवति। अतएव अपवादत्वात् अनेकाल्सित् सर्वस्य इति सूत्रं बाधते ङिच्च इति सूत्रम्। यतोहि एका परिभाषा वर्तते, पर नित्य अंतरंग अपवादानाम् उत्तरोत्तरं बलीयः। परपेक्षया नित्यसूत्रं बलवत् भवति, नित्यपेक्षया अंतरंगस्य बलवत्वम् अस्ति, अंतरंगपेक्षया अपवादस्य बलवत्वम् अस्ति। अतएव पूर्वसूत्रपेक्षया नित्यसूत्रस्य, नित्यपेक्षया अंतरंगस्य, अंतरंगपेक्षया अपवादस्य बलवत्वं प्रतिपादयति इयं परिभाषा। अतएव अपवादः भवति सर्वेभ्यः बलवत्वम्। अतएव तिसॄणां परिभाषाणां कार्यक्षेत्रं किं भवति? अलोन्तस्य इति एका परिभाषा, ङिच्च इति परिभाषा, एवं च अनेकाल्सित् सर्वस्य इति परिभाषा वा परिभाषा सूत्रद्वयं वर्तते। तर्हि कस्य सूत्रस्य किं कार्यं भवति, कार्यक्षेत्रं कथं वर्तते इति यदि विचारः क्रियते, तर्हि एकवर्णात्मकः यत्र आदेशः अलोन्तस्य इति नियमेन अन्त्यस्य अलः स्थाने भवति। अनेक वर्णात्मकः ङिदादेशः ङिच्च इति नियमेन अन्त्यस्य स्थाने भवति। ङित् भिन्नाः अनेक वर्णात्मकाः सिदादेशाश्च समुदायस्य स्थाने भवति। एवं तत्र कार्यं भवति पृथक् पृथक् रूपेण। यत्र एकः एव वर्णः आदिश्यते, एकस्य वर्णस्य आदेशः अलोन्तस्य इति नियमेन अन्त्यस्य अलः स्थाने भवति, अन्त्यस्य वर्णस्थाने आदेशः। यत्र आदेशः अनेक वर्ण विशिष्टा भवति, एवं च तत्र ओकारः इति भवति, यथा अनङ्
अनङ् इत्यत्र यः आदेशः तत्र अनेके वर्णाः सन्ति, अनेकवर्णात्मकः आदेशः एव तो ओङ्कारः तस्य इति भवति, ङित् भवति। यत्र अनेक आदेशः अनेकवर्णविशिष्टः भवति तत्तु सर्वस्य स्थाने भवति इति अनेकाल्सित् सर्वस्य इति सूत्रं कथयति। किन्तु तत्र यदि ओङ्कारस्य संज्ञा भवति तर्हि अन्त्यस्य स्थाने भवति। अनेन तत्र बोधव्यम्। अस्तु नाम ङिच्च इति सूत्रस्य किं प्रयोजनम् इति विचारः क्रियते। ङिच्च इति सूत्रस्य यत् कार्यं तत्तु अलोन्तस्य इति सूत्रेण एव सिद्ध्यति। अलोन्तस्य इति सूत्रं किं करोति? अन्त्यस्य वर्णस्य स्थाने आदेशः भवति इति नियमयति। ङिच्च इति सूत्रम् अपि कथयति अन्त्यस्य अलः आदेशः। तर्हि ङिच्च इति सूत्रं किमर्थं भवति? किमर्थं पाणिनिना एतत् सूत्रं विरचितम् इति यदि प्रश्नः आगच्छति तर्हि किमर्थम् इदं सूत्रं न अनेकालार्थम् इदं सूत्रम् इति नागेशेन उक्तम्। अर्थात् अनेकालिङ्गिति अनेकाल्सित् सर्वस्य इत्यनेन सूत्रेण सर्वादेशः स्यात्। अतः तद्वारणाय ङिच्च इति सूत्रं विरचितम्। यदा आदेशः अनेकवर्णविशिष्टः भवति, यथा मया उक्तम् अनङ्गादेशः भवति, उभङ्गादेशः भवति, तत्र आदेशः अनेकाल्विशिष्टः भवति। तर्हि कुत्र आदेशः? न समुदायस्थाने आदेशः स्यात्। किन्तु एतत् सूत्रं ङिच्च इति सूत्रं कथयति यत्र ओकारः संज्ञा भवति तत्र समुदायस्य स्थाने आदेशः नैव भविष्यति, अन्त्यस्य स्थाने एव आदेशः स्यात्। अग्रे गत्वा उदाहरणमाध्यमेन तत्र कथयामि। अस्य सूत्रस्य अर्थः भवति, अत्र सूत्रे अपि पदद्वयं वर्तते। ङित् इति प्रथमान्तं पदं, च इति अव्ययपदम्। ओकारः इति यस्य सः ङित्, अत्र बहुव्रीहि समासः। अलोन्तस्य इति सूत्रात् अलः अन्त्यस्य च अनुवर्तते। षष्ठी स्थाने योगात् इति सूत्रात् स्थाने इत्यस्यापि अनुवर्तनं भवति। एवं च सूत्रस्य अर्थः भवति षष्ठी निर्दिष्टः यः ङिदादेशः सः अन्त्यस्य स्थाने भवति। एवं च सिद्धान्तकौमुद्यां भट्टोजीदीक्षितेन उक्तम् अयमपि अन्त्यस्य एव स्यात् इति सूत्रार्थः। गुरुतो लिखितम् अस्ति अयमपि अन्त्यस्य एव स्यात्। अर्थात् तत्र अयम् आदेशः अन्त्यस्य स्थाने भवति। षष्ठी निर्दिष्टः यः ङिदादेशः सः अन्त्यस्य स्थाने भवति सूत्रार्थः। अत्र सूत्रे यः चकारः वर्तते सः तु अप्यर्थकः, अपि न पूर्वादेशस्य समुच्चयः भवति। कथं ङिच्च सूत्रम् अनेकाल्सित् सर्वस्य इति सूत्रस्य अपवादभूतं भवति इत्यस्मिन् विषये विचारः करिष्यते। अनेकाल्सित् सर्वस्य इति सूत्रस्य अपवादो भवति ङिच्च इति सूत्रम्। सिद्धान्तकौमुद्याम् अपि भट्टोजीदीक्षितेन वृत्तौ लिखति सर्वस्य इत्यस्य अपवादः। अपवादः नाम अपोद्यते बाध्यते अनेन इति अपवादः।
बाहुलकात् तत्र हलश्च इति सूत्रेण करणे अर्थे घञ् प्रत्ययः भवति। अत्र योगरूढः अयम् अपवादशब्दः एका परिभाषा वर्तते, येन नाप्राप्ते यो विधिः आरभ्यते सः अपवादः। यत्कर्तृक अवश्य प्राप्तिः स उत्सर्गः, अपवादः उत्सर्गस्य बाधकः। यत्कर्तृक अवश्यं प्राप्तं सत्यां यः विधिः नाम यत् शास्त्रम् आरभ्यते सः विधिः आरभ्यमाणः विधिः तस्य अवश्यं प्राप्तस्य विधेः बाधको भवति इति परिभाषायाः अर्थात् अवङ्गादेशः भवति। अवङ्गादयः सर्वे गीतादेशाः अनेकालः एव भवन्ति। यत्र यत्र गीतादेशः भवति तत्र तु आदेशः अनेकवर्णविशिष्टः भवति। यत्र यत्र ङिच् इति सूत्रस्य प्राप्तिर्भवति तत्र सर्वत्र अनेकाल्सित् सर्वस्य इति सूत्रस्यापि प्राप्तिर्भवति। अतएव यदि ङित् अनेकालेषु अपि अनेकाल सूत्रं प्रवर्तेत तदा ङिच् इति सूत्रं व्यर्थं स्यात्। यदि सर्वत्र अनेकाल्सित् सर्वस्य इत्यनेन सूत्रेण समुदायस्य स्थाने आदेशः भवति तर्हि ङिच् इति सूत्रं किं करिष्यति, सूत्रं व्यर्थं स्यात्। अतएव ङिच् इति सूत्रं यथेवयत् तस्य अपवादः भवति। यतो हि अनेकाल्सित् सर्वस्य इति सूत्रस्य अन्यत्र प्रवृत्तिस्थलं वर्तते, चरितार्थम् अस्ति एतत् सूत्रं। यथा जरयाः जरसन्यतरस्याम् इत्यादिषु स्थलेषु अनेकाल्सित् सर्वस्य सूत्रस्य प्रवृत्ति अस्ति, अतएव चरितार्थम्। अस्तु नाम अस्य सूत्रस्य किम् उदाहरणं भवेत्? ङितः अन्त्यादेशस्य उदाहरणं भवति गवाग्रम्। संधि प्रकरणे वर्तते गो युक्त अग्रम इति स्थिते अवंस्फोटायनस्य इति सूत्रेण अवङ्गादेशः प्राप्तः। तर्हि कस्य अवङ्गादेशः? अलोन्तस्य सूत्रेण अन्त्यस्य अलः स्थाने अवङ्गादेशः प्राप्तः। एवंच अस्य आदेशस्य अनेकालत्वात् अनेकाल्सित् सर्वस्य इति सूत्रेण संपूर्णस्य गोशब्दस्य स्थाने अवङ्गादेशः। अलोन्तस्य इति सूत्रं कथयति गोशब्दस्य अन्ते यः वर्णः वर्तते ओकारः, ओकारस्य स्थाने अवङ्गादेशः स्यात्। किन्तु अनेकाल्सित् सर्वस्य इति सूत्रं कथयति नहि नहि एतत् न तव कार्यं भवति, एतत् तु मम कार्यं। यत्र कथम् अवङ् इति अनेकाल, अतएव अनेक वर्ण विशिष्टः आदेशः भवति। अतएव अनेकाल्सित् सर्वस्य कथयति सर्वस्य स्थाने समुदाय स्थाने अवङ्गादेशः नाम गो इति समुदाय स्थाने अवङ्गादेशः स्यात् इति नियमयत्। तत्र आदेशः ङित् भवति, अतः अनेकाल इति सूत्रं बाधित्वा ङिच् इति सूत्रेण अन्त्यस्य अलः नाम उकारस्य स्थाने अवङ्गादेशः। ङिच् सूत्र तत्र गत्वा कथयति नहि नहि तव खेतं भवति। यत्र अनेक अल् विशिष्टः आदेशः तत्र समुदायस्य स्थाने भवति इति
यद्यपि तव क्षेत्रं भवति तथापि अत्र यत्र आदेशः निरादेशः भवति, आदेशे यदि ओकारस्य संज्ञा भवति तर्हि अनेकाल्सित् सर्वस्य सूत्रस्य प्रवृत्तिः नैव भवति। अत्र अनङ् अवङ् इत्यत्र अत्र अवङ् आदेशः भवति, अवङ् इत्यत्र ओकारस्य इ संज्ञा भवति, अतएव इङ्गित् भवति। अतएव ङिच्च इति सूत्रं गत्वा तत्र नियमयति अन्त्यस्य अलः आदेशः। तर्हि गो अग्रम् इत्यत्र गो घटकस्य ओकारस्य स्थाने अवङ्गादेशः इति नियमः। ओकारस्य स्थाने अवङ्गादेशे गवाग्रम् इति रूपं सिद्धं भवति। किन्तु किं भवति, ङिच्च इति सूत्रं सर्वत्र न प्रवर्तते। यद्यपि ङिच्च इति सूत्रम् अनेकाल्सित् सर्वस्य इत्यस्य अपवादभूतं सूत्रं भवति, तथापि ङिच्च इति सूत्रस्य अप्रवृत्तिस्थलम् अपि वर्तते। कुत्रचित् ङिदादेशेऽपि ङिच्च सूत्रं न प्रवर्तते। कुत्र न एकं सूत्रं वर्तते, तुयोः तातं यासिसि अन्यतरस्याम्, अत्र सूत्रे ङिच्च सूत्रं न प्रवर्तते। अनेन सूत्रेण किं भवति न लोट लकारस्य प्रथमा पुरुषस्य एकवचने तु इत्यस्य स्थाने ततङ्गादेशः विद्यते। तु इत्यस्य स्थाने भवतु यथा तु वर्तते, तु इत्यस्य स्थाने ततङ्गादेशः प्राप्तः। तातङ् इत्यस्य इत्यत्र ङकारः इति भवति, अतएव ङित् अयं ङिदादेशः। ङिदादेशस्य किं भवति, यत्र ङित् भवति तत्र तु अन्त्यस्य। तर्हि यदि अन्त्यस्य स्यात् तर्हि तु घटकस्य उकारस्य स्थाने ततङ्गादेशः। किन्तु अत्र किं भवति, समुदायस्य तु इत्यस्य स्थाने ततङ्गादेशः भवति। भवतु भवतात् इति रूपम्। तर्हि अत्र कथं समुदायस्य स्थाने तु इति समुदायस्य स्थाने ततङ्गादेशः, अस्मिन् विषये विचारः वर्तते। ङित् आदेशस्य बहूनि प्रयोजनानि सन्ति। न केवलं यत्र ङित् भवति आदेशः अन्त्यस्य स्थाने भवति इति नियमार्थः। ङित् इत्यस्य अन्यानि अपि प्रयोजनानि सन्ति, यथा गुणनिषेधः, वृद्धिनिषेधः। किङिति च सूत्रं वर्तते। कितिङिति गुणवृद्धि नस्ता। अतएव यत्र ङकारस्य संज्ञा भवति तत्र गुणनिषेधः प्रयोजनम् अस्ति, वृद्धिनिषेधस्य प्रयोजनं वर्तते, एवं च संप्रसारणम् अपि। अतएव अनेक प्रयोजन सद्भावात् अन्यत्र ङित्करणस्य चरितार्थ्यम् अस्ति। अन्यत्र ङित्करणं चरितार्थं वर्तते। अतएव तातङ्ग विषये ङित् मन्दगत्या प्रवर्तते। अतः अनेकाल्सित् सर्वस्य इति सूत्रेण तु इति समुदायस्य स्थाने तातङ्गादेशः सिद्ध्यति। अतएव तातङ्गे ङित्करणस्य अन्यत्र सावकाशत्वात् विप्रतिषेधात् सर्वादेशः इति भाष्ये उक्तम्। अस्य भाष्यकारस्य अयमेव आशयः भवति। ङिच्च इति सूत्रं न अपूर्वं सूत्रं, किन्तु यत्र यत्र ङित्करणस्य अन्यत् फलं नास्ति तत्र ङित्करणं व्यर्थं जायते। एवं तत्र अनेकाल्सित् सर्वस्य इति सूत्रस्य बाधकं भवति ङिच्च। एवं च यत्र ङित्वस्य
अन्यत् फलं वर्तते फलान्तरं विद्यते तत्र अनेकाल इत्यस्य बाधकं न भवति अपवादभूतं न भवति एवं च विप्रतिषेधे परम कार्यम् इति नियमेन अनेकाल सिद्ध सर्वस्य इत्यस्य सूत्रस्य एव प्रकृति अनेन प्रकारेण अस्य सूत्रस्य व्याख्यानम् अस्माभिः कृतम् अस्य सारांशः मया उच्यते समयः अपि सञ्जातः अङ्गिच्च इति परिभाषा सूत्रम् आदेश विषये नियमं करोति इदं सूत्रम् अनेकालार्थम् इदं सूत्रं प्रारब्धम् ङिच्च इति सूत्रम् अनेकाल सर्वस्य इत्यस्य अपवादः स्थानषष्ट्या निर्दिष्टस्य स्थाने जः अन्त्यः तस्य ङितादेशः स्यात् इति सूत्रार्थः निरवकाश विधिः अपवादः मया उक्तं येन न प्राप्ते जो विधि आरभ्यते स अपवादः येन न प्राप्ते नाम येन अवश्य प्राप्ते सः विधि आरभ्यते सः अपवादः एवं च तुयो तातंग्याशिषि अन्यतरस्याम् इति सूत्रे ङिच्च इति सूत्रं नोपतिष्ठते एवं प्रकारेण अद्य अस्माभिः चर्चा विहिता सूत्रद्वयस्य व्याख्यानं जातं समयः सञ्जातः एव अतएव एतदेव उक्त्वा सर्वेभ्यः उपस्थितेभ्यः विद्वद्भ्यः कृतज्ञतां धन्यवादं च विनिवेद्य विरमामि अहम् एवं च आगामिनि बृहस्पतिवासरे अहं न स्थास्यामि परश्वः अहं बेंगलुरु प्रति गमिष्यामि एकमासपर्यन्तं पूर्याम् अहम् अनुपस्थितो भविष्यामि अतएव अपरः कश्चन विद्वान् चर्चां करिष्यन्ति व्याख्यानं करिष्यन्ति अत्र परिभाषा प्रकरणे आदेः परस्य अनेकाल्सित् सर्वस्य एवं च स्वरितेन अधिकारः इति सूत्रत्रयम् अवशिष्टम् अस्ति तद्विषये चर्चा भविष्यति अस्तु नाम एतदेव उक्त्वा विरमामि धन्यवादः जयतु संस्कृतं जयतु भारत धन्यवादः महोदयाः वयं सर्वे कृतकृताः कृतकृत्याः इदानीम् अस्मिन् सन्दर्भे यदि कश्चित् प्रश्नः वर्तते तर्हि अत्र प्रष्टव्यः ताल प्रथम सेशन तो रहबो तमे सेटारे सुजिति ये करिवो मंगलाचरण करिवो राजी गला मु बेसी समय रहबेनी मंगलाचरण प्रथम सेशन ता तमे धन्यवाद दे दियो महोदय नमो नमः अति शोभनं व्याख्यानम् अहं लिंगवती परिभाषा विषये ज्ञातुम् इच्छामि कृपया यदि कथयिष्यति अस्तु परिभाषायाः एकं लक्षणं वर्तते यथा